नमस्कारः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे द्वितीयः पाठः। जनवरी मासस्य 12 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। गतवर्गे अधीतस्य किञ्चित् पुनरावर्तनं कृत्वा अग्रे सरामः। व्याकरणस्य आर्थिकग्रन्थानां परम्परा अस्माभिः दृष्टा। शब्दशास्त्रे व्याकरणे द्विविधा चर्चा भवति। एका शब्दानां प्रक्रियासम्बद्धा, कतिविधानि पदानि भवन्ति, कथं निष्पाद्यन्ते, प्रकृतिप्रत्ययविभागः कथं रूपसिद्धिः इत्यादि विषयाः प्राधान्येन अधीयन्ते। एते एव विषयाश्च अष्टाध्याय्यां पुनश्च काशिकादिषु वृत्तिग्रन्थेषु सिद्धान्तकौमुद्यादिषु प्रक्रियाग्रन्थेषु एतदेव प्राधान्येन प्रतिपाद्यते। अन्ये केचन ग्रन्थाः सन्ति, दार्शनिकग्रन्थाः अथवा आर्थिकग्रन्थाः। तेषु ग्रन्थेषु शब्दस्य अर्थस्य च विषये प्राधान्येन चर्चा क्रियते। शब्दः नाम कः, शब्देन अर्थः कथं बोध्यते, शब्दबोधः कथं भवति, पदे प्रकृतिभागेन कोऽर्थः बुध्यते, प्रत्ययभागेन कोऽर्थः बुध्यते, स्फोटः नाम कः इत्यादयः विचाराः प्राधान्येन येषु ग्रन्थेषु अधीयन्ते ते ग्रन्थाः आर्थिकग्रन्थाः अथवा दार्शनिकग्रन्थाः इत्युच्यन्ते। तेषां विषयाः प्राधान्येन शब्दस्वरूपं, शब्दशब्दार्थसम्बन्धः, वृत्तिः इत्यपि कथ्यते, प्रकृतिप्रत्ययानाम् अर्थाः, शाब्दबोधः, तत्र सहकारिकारणानि इत्यादयः विषयाः एतेषु ग्रन्थेषु विचार्यन्ते। तत्र व्याकरणशास्त्रे प्रमुखाः आर्थिकग्रन्थाः इमे। एतत् स्मर्तव्यम्, एषः विचारः अर्थात् शब्दस्वरूपं, शाब्दबोधः, अर्थविचारः च न केवलं व्याकरणे अपि तु मीमांसायां न्यायशास्त्रे चापि विचार्यते। तेषां ग्रन्थेष्वपि एते विषयाः सन्ति। व्याकरणशास्त्रे तु प्राधान्येन महाभाष्ये, वाक्यपदीये, वैयाकरणमतोन्मज्जनकारिकासु, भूषणे, मञ्जूषायाञ्च इमे विचाराः विद्यन्ते। महाभाष्यं तु सर्वेषां प्रक्रियाविषयकाणाम् आर्थिकविषयाणां च प्रमाणभूतम् इत्यत्र नास्ति सन्देहः। सर्वे अन्ये विचाराः भाष्यमाश्रित्यैव प्रवर्तन्ते। महाभाष्यानन्तरं भर्तृहरिविरचितं वाक्यपदीयं प्रमुखं स्थानं भजते। तत्र प्रायेण एषा चर्चा एव प्राधान्येन क्रियते। कारिकारूपः अयं ग्रन्थः अपि सर्वैः वैयाकरणैः प्रमाणत्वेन स्वीक्रियते। भट्टोजिदीक्षितविरचिताः वैयाकरणमतोन्मज्जनकारिकाः। लघ्वाकारकः अयं ग्रन्थः, केवलं 74 कारिकाः। तेषु एतेषु विषयेषु वैयाकरणानां कः सिद्धान्तः इत्यस्य कथनमात्रं विद्यते। न कापि चर्चा, न वा मतस्य स्थापनं, केवलं सिद्धान्तस्य आविष्कारः एतासु कारिकासु दृश्यते। एताः कारिकाः आधृत्यैव अग्रे वैयाकरणेषु आर्थिकविषयाणां चर्चाः प्रवृत्ताः इति ज्ञातव्यम्। वैयाकरणमतोन्मज्जनकारिकाणां व्याख्यानरूपेण
भट्टोजीदीक्षितस्य भ्रातुष्पुत्रः कौण्डभट्टः वैयाकरणभूषणम् इति ग्रन्थं रचयामास, यत्र विस्तरेण कारिकाणां व्याख्या क्रियते। दर्शनान्तरेषु अर्थात् न्यायशास्त्रे वा मीमांसाशास्त्रे वा अस्मिन् विषये के सिद्धान्ताः इति प्रतिपाद्य तेषां खण्डनपूर्वकं वैयाकरणसिद्धान्तस्य प्रतिष्ठापनं क्रियते कौण्डभट्टेन। तस्य वैयाकरणभूषणस्यैव संक्षेपरूपः वैयाकरणभूषणसारः, सारभूतः अयं ग्रन्थः संक्षेपेण क्रियते। तथापि सर्वेषां दर्शनान्तराणां मतस्य उपस्थापनं, तत्र खण्डने युक्तयः, पुनश्च वैयाकरणसिद्धान्तस्य प्रतिष्ठापनम् इति तु भूषणसारेऽपि अस्ति, किञ्चित् संक्षेपरूपेण क्रियते इत्येव वैयाकरणभूषणस्य भूषणसारस्य च विशेषः। मञ्जूषात्रयी इति ग्रन्थत्रयं नागेशभट्टेन विरचितं। वैयाकरणसिद्धान्तबृहन्मञ्जूषा, वैयाकरणसिद्धान्तलघुमञ्जूषा, परमलघुमञ्जूषा इति 3 ग्रन्थेषु नागेशभट्टोऽपि समानरीत्या, इत्युक्ते दर्शनान्तरीयपूर्वपक्षोपस्थापनं, तेषां खण्डनं, वैयाकरणसिद्धान्तानां प्रतिष्ठापनम् इत्येतया रीत्या सिद्धान्तप्रतिष्ठापनं करोति। कदाचित् नागेशभट्टस्य सिद्धान्तस्य कौण्डभट्टस्य यः सिद्धान्तः तस्य च भेदः दृश्यते। यतोहि नागेशः अर्वाचीनः, अर्वाचीनेषु वैयाकरणेषु अग्रगण्यः, तस्य शैल्यां न्यायशास्त्रस्य प्रभावः अधिकः दृश्यते। तस्य सिद्धान्ताः क्वचित् भिद्यन्ते, इत्युक्ते भूषणसारे ये सिद्धान्ताः वैयाकरणसिद्धान्तत्वेन प्रतिपादिताः त एव मञ्जूषायां विद्यन्ते इति न। भूषणसारस्य सिद्धान्तस्य मञ्जूषा सिद्धान्तस्य च भेदः क्वचित् दृश्यते। तत्र साक्षात् भूषणसारे एवम् उक्तम्, एतद् न युक्तम् इत्येव नागेशः भूषणसारस्य उक्तिः अपि खण्डयति कदाचित्। तत्तु मञ्जूषायाः अध्ययनवेलायाम् अवगम्यते। कौण्डभट्टस्य परिचयः अपि अस्माभिः प्राप्तः। भट्टोजीदीक्षितस्य भ्रातुष्पुत्रोऽयं 17 शताब्देः आदिमभागे आन्ध्रदेशे केलदी संस्थानस्य राज्ञः आस्थाने एषः आसीत्। न केवलं व्याकरणे अपि तु वेदान्ते, तर्कशास्त्रे च अस्य महद्वैदुष्यम् अवर्तत। व्याकरणशास्त्रे 4 ग्रन्थाः, न्यायशास्त्रे 3 ग्रन्थाश्च अनेन रचिताः। भूषणसारस्य ग्रन्थस्य परिचयोऽपि अस्माभिः प्राप्तः। ग्रन्थेऽस्मिन् 14 प्रकरणेषु विचारप्रस्तावः क्रियते। धात्वर्थः, लकारार्थः, सुबर्थः, नामार्थः इत्यादि भिन्नानां प्रकृतीनां प्रत्ययानां च अर्थान् विविच्य अन्ते स्फोटनिरूपणेन ग्रन्थः समाप्तिमेति। तत्र धात्वर्थपरिचयः नामकं प्रथमं प्रकरणम् अस्माभिः अत्र अधीयते। धात्वर्थप्रकरणे वैयाकरणमतोन्मज्जनकारिकान्तर्गताः 22 कारिकाः कौण्डभट्टेन व्याख्याताः। धात्वर्थस्य शब्दबोधस्य च विषये वैयाकरणानां प्रमुखाः बहवः सिद्धान्ताः अस्मिन् प्रकरणे दृश्यन्ते। केचित् प्रश्नाः सन्ति वा? एनी क्वेश्चन्स्? इल्लका। अधुना ग्रन्थस्य अध्ययनम् आरभामहे। ग्रन्थे प्रथमः भागः मङ्गलात्मकः। मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि च शास्त्राणि प्रतन्ते इति भाष्योक्तिः। अतः सर्वेषु ग्रन्थेषु आदौ मङ्गलश्लोकाः विद्यन्ते एव। अत्र वैयाकरणभूषणसारस्य प्रथमः मङ्गलश्लोकः अस्ति। श्रीलक्ष्मीरमणं गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते इति।
अस्मिन् श्लोके द्वेधा अन्वयः कर्तुं शक्यः। गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि। नौमि इत्येतत् क्रियापदं नमस्करोमि इत्यर्थः। कं नौमि? श्रीलक्ष्मीरमणं नौमि। कीदृशः सः श्रीलक्ष्मीरमणः? गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि। स्फोटरूपम् इत्यस्ति। स्फोटरूपम् इत्यपि श्रीलक्ष्मीरमणस्य विशेषणं यदा भवति तदा गौरीरमणरूपिणं स्फोटरूपं श्रीलक्ष्मीरमणं नौमि यतः एतत् सर्वं जगत् विवर्तते इति प्रथमः अन्वयः। गौरीरमणरूपिणं स्फोटरूपं श्रीलक्ष्मीरमणं नौमि यतः यस्मात् एतत् सर्वं जगत् विवर्तते इति। अत्र स्फोटरूपम् इति श्रीलक्ष्मीरमणस्य विशेषणम्। स्फोटरूपं आगच्छति, पश्यामः अग्रे। अथवा द्वितीयः अन्वयः अपि अत्र सम्भवति, यत्र स्फोटरूपम् इति तु जगतः विशेषणम् इति स्वीक्रियते। तथा सति गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि यतः स्फोटरूपम् एतत् सर्वं जगत् विवर्तते इति द्वितीयः अन्वयः। भिन्नैः अथवा भिन्नाभिः व्याख्याभिः भिन्नौ अर्थौ स्वीकृतौ अस्ति। कः अर्थः इति पश्यामः पदशः। श्रीलक्ष्मीरमणम्। श्रीः नाम लोकोत्तरा कान्तिः, तया सहितः लक्ष्मीरमणः। लक्ष्म्याः रमणः लक्ष्मीरमणः, लक्ष्म्याः पतिः नाम विष्णुः। श्रीलक्ष्मीरमणः, श्रीः इत्यनेन लोकोत्तरा कान्तिः इत्युच्यते, अतः श्रीलक्ष्मीरमणः नाम विष्णुः। तं नमस्करोमि, विष्णुं नमस्करोमि। कीदृशोऽसौ विष्णुः? गौरीरमणरूपी। गौरीरमणः, गौर्याः रमणः शिवः। तस्य रूपं गौरीरमणरूपं तदस्य अस्ति इति गौरीरमणरूपिन्। नकारान्तं द्वितीया विभक्तौ गौरीरमणरूपिणम्। अथवा गौरीरमणं स्व अभिन्नतया रूपयति इत्यपि गौरीरमणरूपी। गौरीरमणरूपिन् इति शब्दः द्वेधा निष्पाद्यते। गौरीरमणस्य रूपं गौरीरमणरूपं तदस्य अस्ति इति गौरीरमणरूपी इति मत्वर्थे प्रत्ययः इन्नन्तः। अथवा गौरीरमणं रूपयति इति निजन्तः। रूपयति नाम ग्राहयति, गौरीरमणस्य बोधः भवति अनेनैव इति। उभयथापि स्वीकारे गौरीरमणा भिन्नम् इत्यर्थः। अर्थात् यः श्रीलक्ष्मीरमणः विष्णुः स एव गौरीरमणः शिवः। शिवविष्णुवोः अभेदः अनेन प्रतीयते। योऽसौ गौरीरमणः स एव लक्ष्मीरमणः, तादृशं नमस्करोमि इत्यर्थः। अनेन वैयाकरणानाम् अद्वैतदर्शनानुयायित्वं प्रदर्श्यते। प्राधान्येन वैयाकरणाः अद्वैतदर्शनस्यैव अनुयायिनः, यतोहि अद्वैतदर्शने एव हरिहरयोः अभेदः स्वीक्रियते, नान्येषु दर्शनेषु। विवर्तते इति अस्ति अग्रे, सोऽपि विवर्तः अद्वैतिनां सिद्धान्तः इत्यग्रे पश्यामः। एवं श्रीलक्ष्मीरमणं गौरीरमणरूपिणं नौमि इति प्रथमार्धस्य अन्वयः। तत्र पुनश्च उभयोः पदयोः लक्ष्मीरमणं गौरीरमणम् इत्यत्र लक्ष्मी गौरी इति शक्त्या सहितस्य शिवस्य एवं लक्ष्म्या सहितस्य विष्णोः ग्रहणम्। अनेन निर्गुणस्य मायोपहितत्वद्योतनम्। यथा अद्वैतदर्शने निर्गुणं ब्रह्म मायया उपहितम् इति प्रतिपाद्यते, तथैव अत्र निर्गुणः परमात्मा सर्वदा मायया उपहित एव दृश्यते इति द्योतनार्थमपि लक्ष्मी गौर्योः ग्रहणम् इत्यपि व्याख्याकर्तृभिः प्रतिपाद्यते। सशक्तिकस्य परमात्मनः जगत्कारणकत्वं तत्तु सर्वत्र अङ्गीक्रियते। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम्, अतः
शक्त्या सहितस्यैव परमात्मनः जगत्कारणकत्वम् इति उभयोः शिवशक्त्योः एवं श्रीनाथयोः ग्रहणम् अस्मिन् श्लोके कृतम्। स्फोटरूपम् इत्यस्ति। यथा उक्तं स्फोटरूपमिति कदाचित् लक्ष्मीरमणस्य विशेषणत्वेन कदाचित् जगतः विशेषणत्वेन स्वीक्रियते। अत्र तु लक्ष्मीरमणस्य विशेषणत्वे स्फोटरूपम् इत्यस्य स्फोटाभिन्नम् इत्यर्थः। यथा गौरीरमणरूपी गौरीरमणा भिन्नः गौरीरमणः एव तं रूपयति अथवा तस्य रूपम् अस्य अस्ति इति, तथैव स्फोटरूपम् स्फोटः रूपं यस्य सः स्फोटरूपः अथवा स्फोटं रूपयति इति स्फोटरूपः स्फोटरूपं स्फोटाभिन्नम् इत्यर्थः। कः स्फोटः? स्फुटति प्रकाशितो भवति। किं कः प्रकाशितो भवति? अर्थः। यस्मात् अर्थः प्रकाशितः भवति सः स्फोटः। स्फोटशब्देन शब्दब्रह्म अङ्गीक्रियते। स्फोटः इति वैयाकरणानां परमः सिद्धान्तः। वाक्यपदीयादारभ्य शब्दः इति यद् वर्तते तदेव परब्रह्मस्वरूपम् इति व्याकरणदर्शनस्य सिद्धान्तः। तत् शब्दब्रह्म स्फोटरूपत्वेन अस्माभिः स्वीकृतः विद्यते। स्फोटः नाम कः, कति विधाः स्फोटाः, तत्र वस्तुतः किं तत्त्वम् इत्यादि विचारः सर्वेषु आर्थिकग्रन्थेषु विद्यते। भूषणसारे अन्तिमप्रकरणे अस्ति, मञ्जूषायाम् आदावेव अस्ति, वाक्यपदीये अस्ति। कदाचित् ग्रन्थान्तरे यदा तत् प्रकरणम् अधीयते तदा स्फोटस्य विषये अधिकं ज्ञानं सम्भवति। इदानीं तु स्फोटः नाम शब्दः इत्येव अर्थः। यस्मात् अर्थः स्फुटति स शब्दः स्फोटः इत्युच्यते। स तु केवलं साधारणशब्दो न अपि तु परब्रह्म स्वरूपम् इति अवगन्तव्यम्। अतः स्फोटरूपं श्रीलक्ष्मीरमणं नौमि, शब्दब्रह्मस्वरूपं श्रीलक्ष्मीरमणम् इत्यर्थः। तत्र वाक् चतुर्धा भवति। परा, पश्यन्ती, मध्यमा, वैखरी इति। वैखरी इति तु शब्दस्य अत्यन्तं स्थूलं रूपं, परा इति तु शब्दस्य अत्यन्तं सूक्ष्मं रूपम् इत्युच्यते। तत्र परावाग्रूपः अत्यन्तसूक्ष्मरूपः स्फोटः निर्गुण अद्वयब्रह्मरूपः इत्ययं वैयाकरणानां सिद्धान्तः। अस्मिन् पक्षे स्फोटशब्देन शब्दब्रह्म स्वीक्रियते इति पक्षे शब्दब्रह्मस्वरूपं गौरीरमणाभिन्नं श्रीलक्ष्मीरमणं नौमि इत्यन्वयः। द्वितीयपक्षे तु स्फोटः इत्यनेन शब्दः स्फुटत्यर्थः यस्मात् सः स्फोटः नाम शब्दः। रूप्यते बोध्यते यत् तत् रूपम् अर्थः। तत्र स्फोटरूपम् इत्यत्र द्वौ पदार्थौ, स्फोटः नाम शब्दः, रूपं नाम अर्थः। यद् बोध्यते अथवा रूप्यते तद्रूपं नाम अर्थः। अतः स्फोटश्च रूपञ्च स्फोटरूपं नाम शब्दार्थौ इत्यर्थः। शब्दार्थौ शब्दार्थस्वरूपं जगत्। जगत् नाम प्रपञ्चः अस्माभिः यद्यद् अनुभूयते तत्सर्वमपि द्विविधं भवति। एकं तु पदार्थः अथवा अर्थः, अर्थस्य शब्दः। शब्दार्थात्मकं जगत् इति जगता अन्वयः कर्तुं शक्यते। नामरूपात्मकम् इत्येव उच्यते। नाम नाम शब्दः, रूपं नाम अर्थः। नामरूपात्मकम् अथवा शब्दार्थात्मकम् इति व्युत्पत्त्या स्फोटरूपम् इत्येतत् जगतः विशेषणम्। अवगतम्? अवगतं भगिनि। हा, एवं स्फोटरूपं यतः यतः इति पञ्चम्यर्थे तसिः यस्मात् इत्यर्थः। जनिकर्तुः प्रकृतिः इति अपादानत्वं। यस्मात् लक्ष्मीरमणात् सर्वं जगद्विवर्तते इति अन्वयः। तत्र कथं
पञ्चमी विभक्तिः यतः इत्यत्र तत्र जनिकर्तुः प्रकृतिः इति सूत्रमस्ति अपादानप्रकरणे। जनिकर्तुः प्रकृतिः, तत्र प्रकृतिः इत्यनेन उपादानकारणं स्वीक्रियते भट्टोजीदीक्षितैः। ब्रह्मणः प्रजाः प्रजायन्ते इति तैः उदाहरणं दीयते सिद्धान्तकौमुद्यां। जगति यद्यत् दृश्यते तत्सर्वमपि तस्य सर्वस्यापि प्रकृतिः नाम उपादानकारणं ब्रह्म इति सिद्धान्तः। अतः ब्रह्मणः प्रजाः प्रजायन्ते। अत्रापि अयं लक्ष्मीरमणः स्फोटरूपः गौरीरमणरूपी यः लक्ष्मीरमणः स एव सर्वस्य जगतः उपादानकारणम्। अतः प्रकृतित्वात् पञ्चमी अपादानसंज्ञा, अपादाने पञ्चमी इति पञ्चमी विभक्तिः। यतः नाम यस्मात्, कस्मात्, स्फोटाभिन्नात् गौरीरमणरूपिणो श्रीलक्ष्मीरमणात्। तस्मात् किं भवति, सर्वं जगत् विवर्तते। ब्रह्मणः जगदुपादानकारणत्वं श्रुतिसिद्धं, श्रुतिसिद्धं नाम वेदैरपि प्रतिपादितं। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इत्यादि औपनिषदं वाक्यमस्ति। अतः यतः जायन्ते, यस्मात् सर्वाणि भूतानि जायन्ते इत्यत्रापि एतदेव उक्तमस्ति। सर्वम् एतत् जगत् विवर्तते। एतत् सर्वं जगत्, सर्वं नाम नामरूपात्मकं। यदि स्फोटरूपम् इति जगतः विशेषणं तर्हि स्फोटश्च रूपञ्च स्फोटरूपं नाम नामरूपात्मकं। परिदृश्यमानं यद्यद् अस्माभिः परितः दृश्यते तत्सर्वमपि जगत् विवर्तते। तद्विनापि यद्यपि स्फोटरूपम् इति श्रीलक्ष्मीरमणम् इत्यस्य विशेषणं तत्रापि सर्वं जगत् इत्यनेनैव अयमर्थः सिद्ध्यति। सर्वं जगत् विवर्तते इत्यस्ति। विवर्तः इति पारिभाषिकः शब्दः। अतात्विकः अन्यथाभावः विवर्तः। विवर्तः इति अद्वैतसिद्धान्ते अपि प्रतिपाद्यते, वैयाकरणसिद्धान्ते अपि। कः विवर्तः? इदानीं ब्रह्म अस्ति, जगत् विद्यते, तयोः कः सम्बन्धः इति चेत् तत्र विवर्तः इति कश्चित् पदार्थः स्वीक्रियते। अतात्विकः अन्यथाभावः। अन्यथाभावः नाम परिणामः। इदानीं क्षीरम् अस्ति, क्षीरे किञ्चित् दधि योज्यते चेत् किञ्चित् कालानन्तरं दधिरूपेण परिवर्तते, सः परिणामः इत्युच्यते। सो परिणामः इस् ट्रान्स्फर्मेशन्। अन्यथाभावः, एकः पदार्थः अन्यरूपेण परिवर्तते अथवा परिणमते। एषः वस्तुतः अन्यथाभावः, परिणामः। अतात्विकः अन्यथाभावः, कदाचित् एकं वस्तु अस्ति, अन्यथात्वेन दृश्यते, किन्तु सः अन्यथाभावः न तात्विकः। वस्तुतः अन्यत्वं नास्ति, पूर्वं यदासीत् तदेव अधुनापि विद्यते। सः विवर्तः। परिणामः विवर्तः इति परस्परं विरुद्धं। परिणामः वस्तुतः अथवा तात्विकः अन्यथाभावः। यथा क्षीरं दधिरूपेण परिवर्तते अथवा परिणमते, किन्तु विवर्तः नाम अतात्विकः अन्यथाभावः। सुवर्णस्य खण्डः अस्ति, कुण्डलरूपेण दृश्यते। एकत्र केवलं सुवर्णस्य खण्डः, कश्चित् खण्डः, अन्यत्र कुण्डलं। द्रष्टुं तु कश्चित् भेदः दृश्यते, किन्तु वस्तुतः तत्र अन्यथाभावः नास्ति। पूर्वं यत् सुवर्णं तदेव अधुनापि विद्यते। अतः सः विवर्तः। विवर्तस्य उदाहरणत्वेन दीयते। अतात्विकः, असत्यः अन्यथाभावः विवर्तः इत्युच्यते। एवं लक्ष्मीरमणात् जगत् विवर्तते इत्यनेन किं बोध्यते? सः लक्ष्मीरमणः एव अस्ति, तस्मिन् कोऽपि भेदः नास्ति। जगद्रूपेण सः परिभासते, किन्तु वस्तुतः ब्रह्मस्वरूपमेव सर्वम् इति। एतदेव अयमेव भावः वाक्यपदीयस्य मङ्गलश्लोके अपि दृश्यते। अनादिनिधनं ब्रह्म न विद्यते आदिः निधनं वा, तादृशं ब्रह्म शब्दतत्त्वं
तदेव शब्दः शब्दः एव ब्रह्म यत् अक्षरम् अक्षरं यत् न क्षरति न नश्यति तद् अक्षरं विवर्तते अर्थभावेन शब्दतत्त्वमेव अर्थभावेन विवर्तते अर्थरूपेण विवर्तं प्राप्नोति यस्मात् जगतः प्रक्रिया सिद्ध्यति इति वाक्यपदीयेऽपि समानः सिद्धान्तः प्रतिपादितः भर्तृहरिणा विवर्तते इत्यस्य पुनः विवरणं दीयते तत्त्वात् अप्रच्युतस्य वस्तुनः भेदानुकारेण असत्य अविभक्त अन्यरूपोपग्राहिता विवर्तः तत्त्वात् तत्त्वं नाम वस्तुतः यत् सत्यं तत् तस्मात् अप्रच्युतस्य वस्तुनः यद्वस्तु न च्युतं तस्मात् न अतिरिक्तं तस्य भेदस्य अनुकारेण भेदम् अनुकरोति न तु वस्तुतः भिद्यते भेदः इव असत्यं यत् वस्तुतः नास्ति अतात्विकम् अविभक्तं तस्मात् विभक्तं न तस्मिन्नेव संयुक्तं यद्भवति तादृश अन्यरूपोपग्राहिता अन्यरूपस्य उपग्राहिता विवर्तः पूर्वं यदुक्तं तदेव प्रकारान्तरेण कथ्यते अन्यरूपः इव अस्ति किन्तु तत्तु केवलम् अनुकरणं सः भेदः इत्युक्ते तत्त्वस्य वस्तुनः च यः भेदः सः असत्यः अविभक्तश्च अतात्विकः असत्यः नाम अतात्विकः वस्तुतः नास्ति अविभक्तः मूलतत्त्वस्य तद्वस्तुनः च वस्तुतः विभागः नास्त्येव एतादृशः विशेषः विवर्तनाम्ना उच्यते स्वप्नविषयप्रतिभासवत् स्वप्ने यथा विषयाः प्रतिभासन्ते इदानीं स्वप्ने मया किञ्चित् क्रियते वस्तुतः अहम् इति तत्त्वं स्वप्ने किञ्चिदस्ति तयोः द्वयोः भेदानुकारः अस्ति भेदः इव भासते किन्तु वस्तुतः भेदः अस्ति वा नास्ति वस्तुतः विभागः अस्ति वा नास्ति अतः स्वप्नविषयप्रतिभासवत् तत्त्वादप्रच्युतस्य वस्तुनः भेदानुकारेण असत्य अविभक्त अन्यरूपोपग्राहिता विवर्तः एवं एतत् सर्वं जगत् यस्मात् विवर्तते तं स्फोटरूपं गौरीरमणरूपिणं श्रीलक्ष्मीरमणं नौमि इति श्लोकस्य अर्थः विवर्तवादिनः वैयाकरणाः इति पूर्वमप्युक्तम् अवगतः श्लोकः अवगतं भगिनि अत्रैव श्लोके अस्माभिः अनुबन्धचतुष्टयम् अपि अवलोकयितुं शक्यते प्रायेण शास्त्रग्रन्थानाम् आदौ अनुबन्धचतुष्टयं प्रतिपाद्यते विषयः अधिकारी प्रयोजनं सम्बन्धः इति एते चत्वारः अनुबन्धचतुष्टयम् इत्युच्यन्ते ग्रन्थस्य कः विषयः तस्य अध्ययनेन किं प्रयोजनं कः ग्रन्थाध्ययने अधिकारी सर्वे ग्रन्थाः अध्येतुं न शक्याः इदानीं यः अष्टाध्यायीं न जानाति अथवा व्याकरणस्य मूलतत्त्वमेव न जानाति सः भूषणसारम् अध्येतुं सर्वथा न शक्नोति नावगच्छति अतः बालानां कृते केचन ग्रन्थाः भवन्ति प्रौढानां कृते अन्ये ग्रन्थाः भवन्ति अतः अधिकारी कः अस्य ग्रन्थस्य अध्ययने समर्थः इति सम्बन्धः इति ग्रन्थस्य विषयस्य च कः सम्बन्धः इत्येते अंशाः अनुबन्धचतुष्टयम् इत्युच्यन्ते इदानीम् अत्र अस्य ग्रन्थस्य नाम भूषणसारस्य विषयः कः मङ्गलश्लोके एव स्फोटरूपम् इति उक्तम् अतः श्रीलक्ष्मीरमणाभिन्नः स्फोटशब्दः वस्तुतः स्फोटः नाम शब्दब्रह्म एव विषयः सः स च कीदृशः श्रीलक्ष्मीरमणाभिन्नः नाम परमात्मा एव स्फोटरूपः तस्य ज्ञानं तच्च शब्दरूपं स्फोटः नाम शब्दः अतः तस्य ज्ञानं तत्
स्य ज्ञानं च साक्षात् न सम्भवति इत्यतः तदुपयोगी प्रकृतिप्रत्ययार्थविचारः। आदौ वयं यदा भिन्नविधान् शब्दान् तेषाम् अर्थांश्च अवगच्छामः तदैव स्फोटस्य ज्ञानमपि सम्भवति। अतः स्फोटज्ञाने उपयोगिनां प्रकृतीनां प्रत्ययानाम् अर्थविचारश्च अस्य ग्रन्थस्य वैयाकरणभूषणसारस्य विषयः। प्रयोजनं किं प्रयोजनं? तज्ज्ञानेन स्फोटस्य ज्ञानेन निर्गुणाद्वय ब्रह्मभावरूपः मोक्षः एव अस्य ग्रन्थस्य प्रयोजनं, न तु केवलं शब्दज्ञानं। शब्दज्ञानेन मोक्षसिद्ध्यति इति। अत एव एषः दार्शनिकग्रन्थः। दर्शनग्रन्थाः ते यत्र मोक्षः प्रतिपाद्यते तान्येव दर्शनानि। अतः व्याकरणदर्शनेन किं प्रतिपाद्यते? शब्दब्रह्मणः ज्ञानेन मोक्षसिद्धिः प्रतिपाद्यते। मोक्षः एव प्रयोजनम्। अत्र कः अधिकारी? सकलदर्शनार्थज्ञानपूर्वक महाभाष्यगूढार्थज्ञानवान् इति पेरि सूर्यनारायणशास्त्रिभिः व्याख्याने प्रतिपाद्यते। सकलदर्शनार्थज्ञानपूर्वकम्, अन्येषां दर्शनानां ज्ञानं विना अत्र प्रतिपादितानां सिद्धान्तानां अवबोधः न भवति। अतः दर्शनान्तरज्ञानसहितं महाभाष्यस्य ये गूढाः अर्थाः तेषां ज्ञानं यः प्राप्तवान् अस्ति स एव अस्य ग्रन्थस्य अध्ययने अधिकारी। व्याकरणस्य प्रौढः ग्रन्थः अयम्। अतः व्याकरणस्य मूलविचाराः येन ज्ञाताः स एव एतं ग्रन्थम् अध्येतुं शक्नोति इति तु सत्यमेव। सम्बन्धः ग्रन्थस्य विषयस्य च प्रतिपाद्यप्रतिपादकभावः सम्बन्धः इत्येतत् ग्रन्थस्य अनुबन्धचतुष्टयम्। अग्रे द्वितीयः श्लोकः। अशेषफलदातारं भवाब्धितरणे तरिं शेषाशेषार्थलाभार्थं प्रार्थये शेषभूषणम्। अन्वयः समानः अस्ति। अशेषफलदातारं भवाब्धितरणे तरिं शेषभूषणं शेषाशेषार्थलाभार्थं प्रार्थये इति अन्वयः। अशेषफलदातारम् अशेषाणाम्, अशेषः शेषः शिष्यते इति शेषः, अशेषः नाम सर्वः इत्यर्थः, सकलः। अशेषाणां फलानां दाता। अशेषाणि फलानि शिष्यते इत्युक्ते भगिनि शेषः यत् अवशिष्यते, दट् विच् रिमेन्स् इस् शेष। सामान्यतः सर्वत्र अशेषः नाम सर्वम्, अखिलम् इत्यर्थः। किम् अखिलम् इत्यनेन किमुच्यते? कीदृशानि फलानि? ऐहिकानि, आमुष्मिकानि, अपवर्गः। ऐहिकानि फलानि भवन्ति इहलोके यैः प्रयोजनं, तादृशानि फलानि ऐहिकानि। आमुष्मिकानि, परलोके यत् फलं, परलोक सम्बन्धि यत् फलं तत् आमुष्मिकम् इत्युच्यते। परमं फलं तु अपवर्गः अथवा मोक्षः। एवम् अशेषाणाम् इत्यनेन सर्वेषां फलानाम्, इह परत्र पुनश्च अपवर्गपर्यन्तं यानि फलानि तेषां सर्वेषां फलानां दाता, तादृशं दातारं। भवाब्धितरणे तरिं, भवः नाम संसारः, स एव अब्धिः नाम समुद्रः, संसारसागरः। संसारसागरस्य तरणे अतिक्रमणे, संसारसागरस्य पारं गन्तुं यदि इच्छामः तर्हि तस्मिन् कार्ये तरिहि, तरिहि नाम नौका इत्यर्थः। नावं स्त्रियां नौस्तरणिस्तरिहि। अत्र टङ्कणदोषः अस्ति, नैः इति न नौः, नौः तरणिः तरिहि इत्यमरकोशे नौका इत्यर्थः। संसारसागरस्य अतिक्रमणे नौकारूपः नाम साधनभूतः कः? शेषभूषणः। तादृशं प्रार्थये। किमर्थं प्रार्थये? शेषाशेषार्थलाभार्थं। शेषस्य अशेषाः ये अर्थाः तेषां लाभार्थम्। अत्र शेषः इत्यनेन शेषावतारः पतञ्जलिः स्वीक्रियते।
पतञ्जलिः अनन्तस्य अथवा आदिशेषस्य अवतारः इति वैयाकरणानां विश्वासः। अतः शेषस्य नाम पतञ्जलेः अशेषाः ये अर्थाः सकलाः ये पदार्थाः पतञ्जलिना महाभाष्ये यद्यद्विचारितं तेषां सर्वेषाणामपि अर्थानां लाभार्थं प्राप्त्यर्थं भाष्यकारस्य भाष्यकारेण उक्तानां विचाराणां ज्ञानप्राप्तये इत्यर्थः। तदर्थं प्रार्थये। कं प्रार्थये? शेषभूषणं प्रार्थये। कोऽसौ शेषभूषणः? शेषः नाम आदिशेषः अथवा अनन्तः। सः भूषणं नाम अलङ्कारः यस्य यस्य शेषः अनन्तः अलङ्कारभूतः। कस्य? शिवस्य। शिवः एव सर्पान् अलङ्कारत्वेन धरति इत्यतः शेषभूषणः शिवः अथवा शेषः नाम आदिशेषः भूषणं पर्यङ्कत्वेन भूषणं शयनत्वेन शय्यात्वेन भूषणं यस्य तं नाम विष्णुं। शेषभूषणम् इत्यनेन शिवोऽपि ग्रहीतुं शक्यः विष्णुः अपि ग्रहीतुं शक्यः। पुनः अत्रापि हरिहरयोः अभेदः प्रतिपार एकं क्षणम् अहम् आगच्छामि। हरिः ओम्। क्षम्यतां, पुत्री जाग्रता अतः। शेषभूषणः इत्यनेन शिवः विष्णुः इत्युभयं ग्रहीतुं शक्यम्। अत्रापि हरिहरयोः अभेदः एव प्रतिपादितः। एतदपि एकं ज्ञातव्यं। दीक्षितवंश्यानां भट्टोजीदीक्षितस्य वंशस्य इष्टदेवः हरिहरनाथः, हरिहरस्वरूपः उभयस्वरूपः इति। अत एव प्रथमश्लोके अत्र च उभयत्र हरिहरयोः अभेदः प्रतिपादितः ग्रन्थकारेण। एवम् अशेषफलदातारं सर्वेषां फलानां दातारं
संसारसागरस्य तरणे नौकारूपं भवाब्धितरणे तरिं शेषभूषणं शिवं विष्णुं वा அசேஷ பலதாத்தரம் அதாவது மூணு வித பலங்களை தரும் பவாப்தி தரணே தரிம் அந்த பவாப்தி தரணே தரிம் மட்டும் கொஞ்சம் புரியலக்கா भवाब्धि तरणं भवाब्धिः नाम संसारसागरः भवः नाम संसारः स एव अब्धिः नाम समुद्रः संसारसागरस्य तरणे संसारः एंगर सागरத்தை தாண்டறதுக்கு तरिं नौकारूपं साधनभूतं साधनभूतम् अस्तु नौका एव यथा समुद्रतरणे नौका साधनं भवति तथा संसारसागरस्य तरणे भगवान् साधनर्भूतः इत्यर्थः तादृशं शेषभूषणं शेषाशेषार्थलाभार्थं पतञ्जलेः सर्वेषाम् अर्थानां ज्ञानसिद्ध्यर्थम् अहं प्रार्थये इति द्वितीयः श्लोकः तृतीयः श्लोकः भूषणसारस्य पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतां ढुण्ढिं गौतमजैमिनीयवचनव्याख्यातृभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये इति कौण्डभट्टस्य प्रतिज्ञा अस्मिन् ग्रन्थे किं क्रियते मया इति कौण्डभट्टः प्रतिपादयति अत्र अन्वयः प्रणम्य नमस्कृत्य कं पाणिन्यादिमुनीन् पितरं ढुण्ढिम् इति त्रयः पदार्थाः सन्ति पाणिन्यादिमुनीन् प्रणम्य पितरं प्रणम्य ढुण्ढिं प्रणम्य तत्र पितरम् इत्यत्र विशेषणत्रयं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतां पितरं प्रणम्य ढुण्ढिं च प्रणम्य गौतमजैमिनीयवचनव्याख्यातृभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये इति श्लोकस्य अन्वयः गौतम इत्यारभ्य यथा श्लोके तथैव अन्वयः ततः पूर्वम् एवं तत्र पाणिन्यादिमुनीन् पाणिन्यादयः ये मुनयः व्याकरणशास्त्रस्य आचार्यभूताः त्रयः मुनयः पाणिनिः कात्यायनः पतञ्जलिः मुनित्रयं नमस्कृत्य एवं एते ஸ்கிரீன் இது நெக்ஸ்ட் இது தெரியலக்கா அவ்வளவுதானா இல்ல ஸ்டக் ஆயிடுச்சா சாரி நான் பாஸ் பண்ணிருந்தேன் சாரி ஓகே ஸ்டக் ஆயிடுச்சு இல்ல அது நான் போகும்போது பாஸ் பண்ணிட்டு போனேன் மறந்துட்டேன் ஓகே सो पाणिन्यादिमुनीन् पाणिनिः कात्यायनः पतञ्जलिः इति शब्दशास्त्रप्रवर्तकाः ये आचार्याः तान् प्रणम्य पितरं प्रणम्य कोसौ पिता रङ्गोजिभट्टाभिधः रङ्गोजिभट्टः अभिधा नामधेयं यस्य सः रङ्गोजिभट्टनामकः मे पिता तं पितरं प्रणम्य सः भट्टोजीदीक्षितस्य अग्रजः इति केचन वदन्ति अनुजः इत्यपरे वदन्ति भ्राता इति ज्ञायते कीदृशः पिता द्वैतध्वान्तनिवारणैकफलिका वाग्देवतां सः पिता एव पुंभाववाग्देवता पुरुषरूपा सरस्वती सा च सरस्वती किं करोति द्वैतध्वान्तनिवारणैकफलिका अस्ति द्वैतं द्वैतसिद्धान्तः नाम माध्वदर्शनं परमात्मा जीवात्मनोः द्वैतं आत्यन्तिकं भेदं प्रतिपादयन् सिद्धान्तः द्वैतसिद्धान्तः तदेव ध्वान्तं नाम अन्धकारः तस्य अन्धकारस्य निवारणं नाम निराकरणम् एव एकं नाम मुख्यं फलं यस्याः देवतायाः नाम पिता पितुः एव एतदपि विशेषणं किं फलं द्वैतरूपम् अन्धकारं निवारयति इत्येव मुख्यं फलम् अर्थात् अद्वैतसिद्धान्तं प्रतिपादयति इत्यर्थः सः रङ्गोजिभट्टः अद्वैतसिद्धान्ते
महान् पण्डितः अद्वैतसिद्धान्ते ग्रन्थमेकमपि रचयामास अतः अद्वैतसिद्धान्तस्य प्रतिपादकः इत्यर्थः अत्र द्वैत शब्दे बहुधा व्याख्यानं दृश्यते साक्षादर्थः तु द्वैतसिद्धान्तः नाम माध्वदर्शनम् इत्येव बोध्यते तदेव अभिप्रेतम् इत्यत्रापि संशयः नास्ति द्वैतनिवृत्तिरेव मोक्षः यदा द्वैतज्ञानं निवार्यते परमात्मनः जीवात्मनः च अद्वैतम् अस्माभिः अवगम्यते तदा मोक्षः लभ्यते इति सिद्धान्तः अत्र द्वैतम् इत्यनेन एतदेव इष्टं किन्तु द्वैतशब्दस्य अन्यविधान्यपि व्याख्यानानि बहुधा दृश्यन्ते द्वाभ्यां प्रकाराभ्याम् इतं नाम ज्ञातं द्वीतं यत् प्रकारद्वयेन ज्ञायते तद्वीतं तस्य भावः द्वैतम् इत्यनेन नामरूपे नामरूपात्मकं जगत् इत्युच्यते तत्र नाम रूपं शब्दः अर्थः इति प्रकारद्वयेन यद् ज्ञायते तदेव द्वैतं तदेव ध्वान्तं तद्वैतमेव ध्वान्तं नाम अन्धकारः इत्यग्रे समानम् अतः द्वैतशब्देन द्वैतसिद्धान्तः बोध्यते अथवा नामरूपे इत्यपि द्वैतस्य व्याख्यानं क्रियते अन्यान्यपि सन्ति so there are many different ways in which the word dvaita is interpreted rather than going by the direct interpretation where dvaita would mean the dvaita siddhanta as opposed to advaita okay so whatever the intention it is obvious that what Kaundabhatta meant was the dvaita as we know it generally because advaita sarodharaha ityakhyah ग्रन्थः वेदान्तसूत्र विवरणरूपः ग्रन्थः रङ्गोजीभट्टेन विरचितः अतः सः रङ्गोजीभट्टः अद्वैतसिद्धान्तस्य प्रतिपादकः अत एव तादृशं पितरं यः पिता द्वैतरूपस्य अन्धकारस्य निवारणं करोति तादृशं पितरं प्रणम्य इति एकं विशेषणं पुंभाववाग्देवतां पुमान् भावः नाम आकाररूपः यस्याः पुंभावा नाम पुरुषाकृतिः पुरुषाकृतिः वाग्देवता पुंभावा वाग्देवता पुंभाव वाग्देवता सरस्वती रूपं पितरम् इत्यर्थः रङ्गोजीभट्टनामकं द्वैतरूपस्य अन्धकारस्य निवारणं कुर्वन्तं सरस्वती रूपं पितरं प्रणम्य इति द्वितीयः पदार्थः ढुण्ढिं ढुण्ढिः इत्यनेन गणपतिः उच्यते विघ्नहर्ता विनायकः कदाचित् ढुण्ढिम् इत्यपि पाठः दृश्यते ढुढ्यते नाम अन्विष्यते भक्तैः इति ढुण्ढिः गणपतिः इत्यर्थे प्रसिद्धः अयं शब्दः ढुण्ढ धातोः ढुण्ढ अन्वेषणे इति धातोः इन् प्रत्ययः ढुण्ढिः इति गणपतिं च प्रणम्य अतः पाणिन्यादिमुनीन् पितरं गणपतिं च प्रणम्य इति पूर्वार्धः श्लोकस्य तान् प्रणम्य अहं किञ्चित् करोमि किं करोमि इति प्रतिज्ञा अत्र दृश्यते गौतमजैमिनीय वचनव्याख्यातृभिः दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये सिद्धान्तान् प्रकटये वैयाकरणसिद्धान्तान् कीदृशाः ते सिद्धान्ताः गौतमजैमिनीय वचनव्याख्यातृभिः दूषिताः अत्र गौतम इति पाठः तत्त्वदर्शिनी व्याख्यानेन अङ्गीकृतः कदाचित् गौतम इत्यपि दीयते गौतमः अथवा कदाचित् गौतमः इत्युच्यते न्यायसूत्राणां कर्ता जैमिनिः पूर्वमीमांसासूत्राणां कर्ता यथा व्याकरणशास्त्रस्य पाणिनिः तथा न्यायशास्त्रस्य मूल ऋषिः गौतमः मीमांसाशास्त्रस्य पूर्वमीमांसा शास्त्रस्य मूलभूतः प्रमाणभूतः आचार्यः जैमिनिः गौतमजैमिनीयानि वचनानि गौतमस्य जैमिनेश्च यानि वचनानि गौतमजैमिनीय वचनानि तेषां
व्याख्यातृभिः ये गौतमस्य वचनानि अर्थात् न्यायसूत्राणां व्याख्यातारः पूर्वमीमांसासूत्राणां च व्याख्यातारः। एतत् स्मर्तव्यम्, एषः किं कथयितुं प्रवर्तते इति। कौण्डभट्टः वदति, इदानीम् अस्माकम् आचार्यः अस्ति पाणिनिः, एवं न्यायशास्त्रस्य मूलाचार्यः गौतमः, पूर्वमीमांसायाः आचार्यः जैमिनिः। एते त्रयः अपि आचार्याः समानम् अर्थम् आविष्कर्तुं प्रयतन्ते। ऋषीणाम् आचार्याणां परस्परं मतभेदः नास्ति इति कौण्डभट्टस्य अभिप्रायः। यान् अर्थान् पाणिनिः अभिप्रेतवान् तानेव गौतमः जैमिनिः च अभिप्रेतवान् इति। तथापि व्याकरणशास्त्रे, न्यायशास्त्रे, मीमांसाशास्त्रे च महान् भेदः दृश्यते, अभिप्रायभेदः दृश्यते। कथं सः अभिप्रायभेदः जातः? न तु आचार्याणां परस्परं वैमत्यम्, अपि तु तेषां व्याख्यातॄणां वैमत्यं। न तु गौतमस्य जैमिनेः वा गौतमेन जैमिनिना वा साक्षात् न दूषिताः व्याकरणसिद्धान्ताः। यान् सिद्धान्तान् अधुना कौण्डभट्टः भूषणसारे प्रतिपादयितुम् इच्छति, ते सिद्धान्ताः साक्षात् गौतमेन जैमिनिना वा न दूषिताः। तेषां सूत्रेषु एतद्विषये साक्षात् किमपि नोच्यते अथवा एतद्विरुद्धं नोच्यते। कुत्र वैरुध्यं दृश्यते? तेषां वचनानां व्याख्यानेषु। अतः गौतमजैमिनीयवचनव्याख्यातृभिः, गौतमस्य वचनानां ये व्याख्यातारः, न्यायसूत्राणां व्याख्याकर्तारः, तथा पूर्वमीमांसासूत्राणां भाष्यं वा अन्ये ग्रन्थाः वा तेषु ग्रन्थेषु दूषिताः, दोषवत्वेन प्रदर्शिताः सिद्धान्ताः। नाम यान् सिद्धान्तान् वयं वैयाकरणाः अङ्गीकुर्मः, तान् सिद्धान्तान् न्यायसूत्रस्य व्याख्यातारः एवं मीमांसासूत्राणां व्याख्यातारश्च दूषितवन्तः स्वग्रन्थेषु। अतः व्याख्यातृग्रहणेन गौतमादिमुनीनां पाणिन्यादीनां च परस्परम् अविरोधः एव इति सूच्यते। अत एव वचनव्याख्यातृभिः दूषितान्, न तु गौतमजैमिनि दूषितान् इति न वदति। गौतमेन दूषिताः जैमिनिना दूषिताः इति न कथयति। तेषां वचनानां व्याख्यातृभिः दूषिताः ये सिद्धान्ताः, सिद्धान्तान् नाम वैयाकरणसिद्धान्तान् उपपत्तिभिः प्रकटये। उपपत्तिः नाम साधकप्रमाणं, सिद्धान्तं साधयितुं यानि प्रमाणानि भवन्ति तान्येव उपपत्तिः इत्युच्यन्ते। अतः साधकप्रमाण उपन्यासरूपाभिः युक्तिभिः अस्माकं सिद्धान्ताः एव युक्ताः। किमर्थं युक्ताः? तत्र किं किं प्रमाणम् इति कथयित्वा तान् सिद्धान्तान् प्रकटये, सम्यक् स्पष्टीकरोमि इत्यर्थः। किञ्च तेषां वचः दूषये। तेषां केषां? गौतमजैमिनीयवचनव्याख्यातॄणां, न्यायसूत्राणां ये व्याख्यातारः, मीमांसासूत्राणां च ये व्याख्यातारः, तेषां वचः नाम वचनानि, एकं वचनम् इति न, जातौ एकवचनं नाम तेषां सर्वाणि वचनानि दूषये। दूषणं नाम किं? साक्षात् दूषणं नाम तस्य किं निन्दा इत्यर्थः न। अधुना यथा अस्माकं राजनीतिज्ञैः क्रियते परस्परदोषारोपणं, तन्न केवलं निन्दा इत्यर्थः न। दूषणं नाम किं? बाधकप्रमाण उपन्यासः। तत् युक्तं न इति प्रतिपादयितुं किं प्रमाणं? तस्य उपन्यासेन बाधकप्रमाण उपन्यासरूपाभिः युक्तिभिः दूषये। नाम ते सिद्धान्ताः युक्ताः न, अपि तु वैयाकरणैः स्वीकृताः सिद्धान्ताः एव युक्ताः इति अहं प्रतिपादयामि अस्मिन् ग्रन्थे। अर्थात् न्यायसूत्रस्य न्यायशास्त्रस्य मीमांसाशास्त्रस्य च मतान् प्रस्तुत्य तेषां बाधकप्रमाणानि उपन्यस्य साधकप्रमाण उपन्यासपुरस्सरं वैयाकरणसिद्धान्तान् प्रतिपादयामि इति कौण्डभट्टः प्रतिजानीते।
तेन किं ज्ञायते नूतनतया कमपि सिद्धान्तं वक्तुं न इच्छति कौण्डभट्टः मम अयं सिद्धान्तः इति न अपि तु स्वमतविरुद्ध मतान्तरखण्डनम् अस्माकं वैयाकरणमतस्य विरुद्धानि यानि मतान्तराणि तेषां खण्डनं स्वमतस्य नाम वैयाकरणमतस्य स्थापनं च अस्य ग्रन्थस्य उद्देश्यम् अवगतम् अवगतं भगिनि एवं पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणैकफलिकां पुंभाववाग्देवतां ढुण्ढिं गौतमजैमिनीयवचनव्याख्यातृभिर्दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये तेषां वचो दूषये परमतनिराकरणपूर्वकम् अस्मन्मतस्य प्रतिपादनं करोमि इति कौण्डभट्टस्य प्रतिज्ञा भूषणसारस्य आदौ பாணின்யாதி முனியின் பிரணம்ய பாணினிய நமஸ்காரம் பண்ணிட்டு பிதாவை நமஸ்காரம் பண்ணிட்டு அதாவது அங்க அதாவது பிதாவை வந்து சரஸ்வதி ரூபம் அப்படின்னு சொல்றாங்க சொல்றாங்க பத்ரி பும்பாவம் சொல்லும்போது புருஷ ரூபம்ல இருக்காரு அவரை வந்து சரஸ்வதியா சொல்றேன் அப்படி சொல்றாரு ஆமா வாக்தேவதா சரஸ்வதியே புருஷ ரூபத்துல வந்திருக்கா புருஷா கஹ புருஷா மம பிதா எங்க சரஸ்வதியே இந்த ரூபத்துல வந்திருக்காங்கிற அர்த்தத்துல நாசம் பண்றாரு அவர் சரஸ்வதி புருஷனா இருந்துட்டு சரஸ்வதி ரூபம்ல இருக்காரு அந்த மாதிரி சரஸ்வதியே புருஷ ரூபத்துல இருக்கிற மாதிரி சரஸ்வதியே தான் ஆனா சரஸ்வதி ஸ்திரீ தானே இவர் வந்து புருஷர் பும்பாவ வாக்தேவதா சரஸ்வதி தான் रूपकालङ्कार स एव वाग्देवता पुरुषरूपेण सरस्वती एव इत्यर्थः रूपकालङ्कार अग्रे श्लोकद्वयं विद्यते क्वचित् पुस्तकेषु दृश्यन्ते वैयाकरणभूषणसारस्य सर्वेषु प्रश्नः अस्ति वा वैयाकरणभूषणसारस्य सर्वेषु पुस्तकेषु अयं श्लोकः न दृश्यते अतः प्रायः प्रक्षिप्तः बहुषु पुस्तकेषु नास्ति किन्तु कदाचित् विद्यते अतः पश्यामः सरलः श्लोकः वाग्देवी यस्य जिह्वाग्रे नरीनर्ति सदा मुदा भट्टोजिदीक्षितमहं पितृव्यं नौमि सिद्धये यस्य जिह्वाग्रे यस्य जिह्वायाः रसनायाः अग्रभागे वाग्देवी नाम सरस्वती सदा सर्वदापि मुदा सन्तोषेण नरीनर्ति अतिशयेन नृत्यति नाम सरस्वत्याः विलासः तस्य वाणीषु विद्यते तादृशं पितृव्यं पितुः भ्राता पितृव्यं भट्टोजिदीक्षितम् अहं सिद्धये ईप्सितस्य सिद्धये नौमि प्रणमामि इत्यर्थः भट्टोजी दीक्षितस्य वन्दन रूपः अयं श्लोकः नरीनर्ति अतिशयेन नृत्यति इति यंग लुक् इति उच्यते मोमुदीति इत्यादि प्रयोगाः बोभवीति अतिशयेन नृत्यति इत्यर्थः यस्य जिह्वाग्रे वाग्देवी सन्तोषेण नरीनर्ति स्वस्य विलासं प्रदर्शयति तस्य वाग्द्वारा तादृशं भट्टोजी दीक्षितं मम पितृव्यं प्रणमामि मुदा नाम सन्तोषेण इत्यर्थः अन्यः श्लोकः अयमपि प्रायेण प्रक्षिप्तः यतोहि बहुषु नोपलभ्यते नत्वा गणेशपादाब्जं गुरूनथ सरस्वतीं श्रीकौण्डभट्टः कुर्वेऽहं वैयाकरणभूषणम् गणेशपादाब्जं गुरून् अथ सरस्वतीं नत्वा प्रणम्य अहं श्रीकौण्डभट्टः वैयाकरणभूषणं कुर्वे एतान् सर्वान् नमस्कृत्य अहं वैयाकरणभूषणं नाम ग्रन्थं करोमि इति उच्यते पूर्वमपि ढुण्ढिम् इत्यनेन गणेशस्य वन्दना विहिता वाग्देवता इत्यनेन सरस्वत्याः अपि स्मरणं कृतम् अतः पुनरपि एषः श्लोकः प्रायेण न युज्यते कदाचित् पुस्तकेषु दृश्यते इति पञ्चश्लोकाः मङ्गलभूताः
उक्ताः एतावदुक्त्वा अयं वैयाकरणभूषणसारः वैयाकरणमतोन्मज्जनकारिकाणां व्याख्यारूपः इत्युक्तं। भट्टोजीदीक्षितानां याः कारिकाः तासां व्याख्यारूपः। अतः किं क्रियते? व्याख्यानं नाम मूलग्रन्थम् उद्धृत्य तस्य विवरणादिकं दीयते। अतः इदानीं वैयाकरणमतोन्मज्जनकारिकाम् अवतारयति। वैयाकरणमतोन्मज्जनकारिकायाः कश्चित् मङ्गलश्लोकः अस्ति। तस्य मङ्गलश्लोकस्य इदम् अवतरणं अग्रिमकक्ष्यायां पश्यामः। अत्र समापयामः। भगिनी, எனக்கு இந்த பேப்பரோட சேர்ந்து வந்து பூஷணசாரக இருக்கு, வையாகரண சித்தாந்த கௌமுத்யாம் முச்சு சன் பிரகரணம் இருக்கு, அப்புறம் ஞாபக சங்கிரகமும் இருக்கு. உங்களுக்கு எதை எடுக்க முடியுமான்னு கேட்கலாம் நினைச்சேன்.